जावा मध्ये कन्स्ट्रक्टर ओवर्लोडिंग विषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम् पाठेऽस्मिन् वयम् किं नाम कन्स्ट्रक्टर ओवर्लोडिंग इति तथा कन्स्ट्रक्टर ओवर्लोडिंग कथं करणीयमिति च ज्ञास्यामः वयमत्र उबुन्तु वर्जन 1110 जावा डेवलपमेंट किट 16 तथा एक्लिप्स 370 च उपयुञ्ज्महे पाठमिदम् अनुसर्तुं भवन्तः जावा मध्ये एक्लिप्स उपयुज्य कन्स्ट्रक्टर रचयितुं समर्थाः भवेयुः न चेत् तत्सम्बद्धपाठार्थम् अधोनिर्दिष्टजालपुटं पश्यन्तु www.spoken-tutorial.org कन्स्ट्रक्टर ओवर्लोडिंग नाम किम् क्लास् एकस्य अनेक कन्स्ट्रक्टर डिफैन् करणम् पैरामीटर प्रकारः अपि च पैरामीटर संख्ययोः व्यत्यासः भवेत् वयमधुना कन्स्ट्रक्टर ओवर्लोड कथं करणीयमिति पश्यामः एक्लिप्स मध्ये अहं द्वे वेरियेबल् तथा एकं मेथड् युक्तं क्लास स्टुडेन्ट् इति क्लास् एकं रचितवान् अस्मि आदौ वयं पैरामीटराइज्ड कन्स्ट्रक्टर एकं रचयाम तदर्थं स्टुडेन्ट् इति टङ्कयित्वा ब्रेकेट् मध्ये इन्ट् नम्बर स्ट्रिंग the name इति टङ्कयतु कर्ली ब्रेकेट् मध्ये roll number समं नम्बर सेमिकोलन् अपि च नमे समं the name सेमिकोलन् इति टङ्कयतु एवं वयं पैरामीटर द्वययुक्तं कन्स्ट्रक्टर एकं रचितवन्तः स्मः अधुना कन्स्ट्रक्टर काल् कुर्मः अतः मेन् मेथड् मध्ये न्यू स्टुडेन्ट् इति टङ्कयित्वा पेरन्थिसिस् अपि च सेमिकोलन् नुदतु वयं कन्स्ट्रक्टर स्टुडेन्ट् इस् अनडिफाइन्ड इति दोषं प्राप्नुमः वयं पैरामीटर द्वययुक्तं कन्स्ट्रक्टर इदं डिफैन् कृतवन्तः किन्तु पैरामीटर रहितं कन्स्ट्रक्टर इदं काल् कृतवन्तः अतः दोषः प्राप्तः अतः अस्माभिः आर्ग्युमेण्ट्स् प्रेषितव्यानि अतः ब्रेकेट् मध्ये 22 डबल कोट्स् अन्तः रं इति टङ्कयतु अधुना दोषः परिहृतः अधुना मेथड् काल् कुर्मः अतः न्यू अस्य पृष्ठतः स्टुडेन्ट् s समं न्यू स्टुडेन्ट् इति टङ्कयतु अधुना ऑब्जेक्ट s इदम् उपयुज्य स्टुडेन्ट्डेटेल इति मेथड् इदं पुनः काल् करोतु अधुना सञ्चिकां रक्षयित्वा रन् करोतु वयं 22 अपि च रं इति फलितं पश्यन्तः स्मः वयमधुना पैरामीटर रहितं कन्स्ट्रक्टर डिफैन् कुर्मः स्टुडेन्ट् इति टङ्कयित्वा पेरन्थिसिस् स्थापयतु कर्ली ब्रेकेट् मध्ये roll number समं 0 इति टङ्कयतु अपि च नमे समं डबल कोट्स् मध्ये हैफन् टङ्कयतु इदं नामरहितमिति सूचयति अधुना वयं पैरामीटर रहितं कन्स्ट्रक्टर काल् कुर्मः अतः स्टुडेन्ट् s1 समं न्यू स्टुडेन्ट् इति टङ्कयित्वा पेरन्थिसिस् सेमिकोलन् च नुदतु पैरामीटर रहितं कन्स्ट्रक्टर रचितमस्माभिः अतः अधुना दोषाः न सन्ति s1 डोट् स्टुडेन्ट्डेटेल इति टङ्कयतु सञ्चिकां रक्षयित्वा रन् करोतु अतः वयं 0 अपि च डेश् इति फलितं प्राप्नुमः डिफॉल्ट् कन्स्ट्रक्टर अपि काल् अभवत् इदमेव कन्स्ट्रक्टर ओवर्लोडिंग वयम् अन्यदन्यत् पैरामीटर युक्तं कन्स्ट्रक्टर द्वयं प्राप्तवन्तः स्वभावतः एव कन्स्ट्रक्टर् द्वयमपि एकमेव नाम प्राप्नोत् पैरामीटर एषां प्रकारानुसारं तथा संख्यानुसारं कन्स्ट्रक्टर काल् भवति वयमधुना कन्स्ट्रक्टर ओवर्लोडिंग अस्य प्रयोजनानि पश्यामः अस्माभिः पैरामीटर द्वयात्मकं कन्स्ट्रक्टर काल् क्रियते चेत् किं भवतीति पश्यामः तदर्थं स्टुडेन्ट् s3 समं न्यू स्टुडेन्ट् पेरन्थिसिस् सेमिकोलन् इति टङ्कयतु यदि ब्रेकेट् अस्यान्तः नमे आर्ग्युमेण्ट् लिखित्वा तदनन्तरं roll number टङ्कयते तर्हि किं भवतीति पश्यामः डबल कोट्स् मध्ये रजु 45 इति टङ्कयतु
वयं कन्स्ट्रक्टर स्टुडेन्ट् विथ पैरामीटर स्ट्रिंग int इस् अनडिफाइन्ड इति दोषं प्राप्नुमः वयमधुना कन्स्ट्रक्टर डिफाइन कुर्मः तदर्थं स्टुडेन्ट् इति टङ्कयित्वा ब्रेकेट् मध्ये स्ट्रिंग the name int rno इति टङ्कयतु अत्र प्रथमं पैरामीटर स्ट्रिंग अपि च द्वितीयं पैरामीटर int च स्तः कर्ली ब्रेकेट् मध्ये roll number समं rno अपि च नमे समं the name इति टङ्कयतु व्यवस्थां रक्षयतु अधुना दोषः परिहृतः अधुना मेथड् इदं काल् कुर्मः s3 डोट् स्टुडेन्ट्डेटेल इति टङ्कयतु सञ्चिकां रक्षयित्वा रन् करोतु अधुना 45 अपि च राजु इति फलितं प्राप्नुमः यदा अस्माभिः कन्स्ट्रक्टर काल् क्रियते तदा पैरामीटर विषये चिन्तनीयमिति नास्ति किमर्थमित्युच्यते अन्यदन्यत् पैरामीटर युक्तानि अन्यदन्यत् कन्स्ट्रक्टर अस्माभिः डिफाइन कृतानि सन्ति अतः सम्यक् कन्स्ट्रक्टर ओवर्लोड् सम्भवति अतः वयमधुना एकमेव पैरामीटर युक्तं कन्स्ट्रक्टर एकं डिफाइन कुर्मः तत्तु roll number इति स्यात् स्टुडेन्ट् इति टङ्कयित्वा ब्रेकेट् मध्ये int num इति टङ्कयतु कर्ली ब्रेकेट् मध्ये roll number समं num इति टङ्कयतु अपि च नमे समं नो नमे अधुना कन्स्ट्रक्टर काल् कुर्मः अतः वयम् अधुना आर्ग्युमेण्ट् एकमेव पास् कुर्मः स्टुडेन्ट् s4 समं न्यू स्टुडेन्ट् पेरन्थिसिस् मध्ये 61 सेमिकोलन् इति टङ्कयतु तदनन्तरं s4 डोट् स्टुडेन्ट्डेटेल सञ्चिकां रक्षयित्वा रन् करोतु अतः वयं 61 तथा नो नमे इति फलितं प्राप्नुमः न्यू यदा एक्सिक्यूट् सम्भवति तदा कन्स्ट्रक्टर ओवर्लोड् अपि सम्भवति पैरामीटर अनुसृत्य यथायोग्यं कन्स्ट्रक्टर ओवर्लोड् सम्भवति एवं कन्स्ट्रक्टर ओवर्लोडिंग प्रक्रिया प्रचलति एवं पाठेऽस्मिन् वयं कन्स्ट्रक्टर ओवर्लोडिंग विषयं कन्स्ट्रक्टर ओवर्लोडिंग विधानं च ज्ञातवन्तः स्वावलोकनार्थम् एम्प्लॉयी क्लास अस्मै बहूनि कन्स्ट्रक्टर्स् रचयित्वा ओवर्लोड् करोतु स्पोकन ट्युटोरियल प्रोजेक्ट विषये इतोप्यधिकं ज्ञातुं कृपया अधो विद्यमानं वीडियो पश्यन्तु http:// spoken-tutorial.org/what is a spoken tutorial एतत् स्पोकन ट्युटोरियल प्रोजेक्ट इत्यस्य सारांशं दर्शयति यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिमम् उपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन ट्युटोरियल प्रोजेक्ट टॉक टू ए टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था आईसीटी म्हृद् भारतसर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु वयं पाठस्यान्तं प्राप्तवन्तः धन्यवादाः अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपत्तनम्